ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम मणिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम मदोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्ण परब्रह्मणे नमः उत्तिष्ठन्तु बोधविशाचायते भूमिधारका एतेषामविरोधेन ब्रह्मकर्म समारभे पृथिव्याः अक्षन्तలు పట్టుకోండి मेरा प्रसरूः कूर्मो देवतासूनञ्जन्दः आसने विनियोगः अनन्तासनाय नमः प्रणवस्य परमात्मा देवता तैवे गायत्री छन्दप्राणायामे विनियोगः श्वासं చేసి వెనక్కి తీసుకుంది ओम भोः प्राणायामं చేయండి ओम भोः ओम भवः ओम शिवः ओम महः ओम जनः ओम तपः ओम सत्तो ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अक्षन्तలు పట్టుకోండి उमाभोज्योतिरसामृतं ब्रह्मपूर्धस्वरं शिवाभ्यां सुरेश्वरमुहूर्तेऽत्र पृथिव्यायां जम्बोद्योगे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीकृष्णावेण्यां गोदावरीयोर्मध्यप्रदेशे अस्मिन् वर्तमानेन व्यवहारिकचान्द्रमानेन प्रभवादि षष्टिसंवत्सराणां मध्ये स्वस्तिश्रीक्रोधनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपदमासे शुक्लपक्षे दशम्यायां मृगवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुण विशेषणविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य पिल्लिकुलगोत्रोद्भवस्य माशेट्टि वेङ्कन्नानामधेयस्य धर्मपत्नी विजयानाम्नीं कार्तिकनामधेयस्य कारुण्यानाम्नीं भद्रम्मानाम्नीं सह कुटुम्बस्य